शुभम भगवान सज्जिता छात्र आसीत् तत्र अस्माकं सङ्काये पश्चात् टोरोण्टो यूनिवर्सिटि मध्ये न्यायविज्ञानं गृहीष्यते तर्हि तत्र भवान् गुरुग्रन्थसारः किञ्चित् वक्ष्यति ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवंश्च। हे कृष्ण करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिकान्त राधाकान्त नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। ओम नमो भगवते वासुदेवाय। सर्वेभ्यः नमो नमः। अद्य अहं भवतां समक्षे कस्मिंश्चित् विषये किञ्चन कथयितुम् इच्छामि। तत्पूर्वम् अहं स्वपरिचयं दास्यामि। मम नाम शुभम सिन्ध्वानी। अहं मैगिल विश्वविद्यालये छात्रोऽस्मि। मैगिल विश्वविद्यालये अहं जीवविज्ञानम् अपठम्। भूतकाले अहं चिकित्सकः भवितुम् इच्छामि स्म, किन्तु अधुना अहं सितंबर मासे न्यायविज्ञानं पठिष्यामि। मम गृहं टोरोण्टो क्षेत्रे अस्मि। अद्य अहं गुरुग्रन्थ साहिबस्य विषये वदिष्यामि। गुरुग्रन्थ साहिबः सिख धर्मस्य मुख्य धार्मिक शास्त्रमस्ति। वस्तुतः तत् ग्रन्थस्तु सिख भक्तानां एकादशं गुरुः अस्ति। तत् ग्रन्थं ते प्रतिदिवसं श्रद्धया पठन्ति स्मरन्ति च। मम मातुः पितुः च सिख धर्मे आस्था अस्ति, अतः अहमपि किञ्चन सिख धर्मज्ञानं प्राप्नोमि। धर्मरूपे अहं वैष्णव इति मन्ये। यदा अहं गुरुग्रन्थ साहिबं पठामि तदा अहं बोधितुं शक्नोमि यत् गुरुग्रन्थ साहिबस्तु वस्तुतः एकं वैष्णव शास्त्रमस्ति। गुरुग्रन्थ साहिबे अनेके वैष्णव सिद्धान्ताः सन्ति। अहं च तेषां सिद्धान्तानां विषये वक्तुम् इच्छामि। मम प्रथम विचारम् एतत् अस्ति यत् गुरुग्रन्थ साहिबे सिख धर्मस्य प्रथम च मुख्य गुरु श्री गुरुनानक देवः सदैव रामस्य कृष्णस्य गोविन्दस्य गोपालस्य चादि वर्णनं करोति इति। सः स्वभक्ताभ्यः भज गोविन्दं भज रामं चादि इति उपदेशाः ददाति। तस्य विष्णु तत्व भगवत्सु अति आस्था श्रद्धा चास्ति। गुरुनानक देवः महावैष्णवः इति अहं मन्ये। रामाय तद्भक्ति अतुल्यास्ति। मह्यं गुरुग्रन्थ साहिबः गुरुनानक देव वाणी च सुवैष्णव भक्तिः कर्तुं प्रेरणा यच्छतः। गुरुग्रन्थ साहिबे एतत् कथयत्, आपे गोपी कहना है प्यारा, बन आपे गौ चराहा, आपे सावल सुंदर प्यारे, आपे बंसी बजाहा। अर्थात तद प्रिय प्रभुः कृष्णः गोपी चैवस्ति, तस्य वर्णं श्यामः स च मुरली प्रणेता अस्ति। यदि वयं ब्रह्मसंहितं पठामः तत् शास्त्रे ब्रह्मा कथयत्, वेणुं क्वाणान्तं अरविन्ददलायताक्षं बलवतांसं असितं बुधसुन्दरांगं कंदर्पकोटिकमणीय विशेष शुभं गोविन्दम् आदिपुरुषं तम् अहं भजामि इति। अतः वयं द्रष्टुं शक्नुमः यत् गुरुग्रन्थ साहिबे यः प्रभु अस्ति सः प्रभु ब्रह्मसंहिताशास्त्रे अपि अस्ति। तत्पश्चाते गुरुग्रन्थ साहिबे जो गर्भे सो पिचसी प्यारे जप नानक भगत समाह इति आलिखित।
अर्थात श्री गुरु नानक देवः खलु रूपेण तत् प्रिय कृष्ण वर्ण प्रभुं स्मरति भजति च। मम द्वितीय विचारं सिख महापुरुषाः गुरवः च वाहेगुरु नाम्ना वैष्णव तत्व भगवतः संबोधितं कुर्वन्ति इति। एक सिख महापुरुषः भाई गुरुदासः स्ववाणी एतत् अरचयत्। सतजुग सतगुर व्यासदेव ववा विषाण नाम जपावे, द्वापर सतगुर हरे कृष्ण हाहा हरि हरि नाम जपावे, त्रेता सतगुर राम जी रारा राम जपा सुख पावे, कल जुग नानक गुर गोबिंद गागा गोबिंद नाम अलावे, चारे जागे चाहु जुगी पांचे विजय संवाई, चारों अक्षर एक कर वाहे गुरु जप मंत्र जपावे इति। अर्थात सतयुगे विष्णु वासुदेव रूपे अवतरित थी, अतः वाहे गुरोः वकार प्राप्तः। वाहे गुरु शब्दस्य च वकारेण विष्णु संस्मारितः। द्वापर युगे सतगुरु हरे कृष्ण रूप अवतरति, अतः वाहे गुरु हकार प्राप्तः। वाहे गुरु शब्दस्य च हकारेण हरे कृष्ण संस्मारितः। त्रेता युगे सतगुरुः राम रूपे अवतरति, अतः वाहे गुरोः रकारः प्राप्तः। वाहे गुरु शब्दस्य च रकारेण राम संस्मारितः। कलयुगे सतगुरुः गोविंद रूपे अवतरति, अतः वाहे गुरोः गकारः प्राप्तः। वाहे गुरु शब्दस्य च गकारेण गोविन्दः संस्मारितः। यदा एते चतुरक्षराः युक्ताः तदा वाहे गुरुः संस्मारितः। अतः मम विचारे वाहे गुरु शब्दे चतुर्मुख्य वैष्णव अवताराः राम हरे कृष्ण गोविंद विष्णु च इति संबोधिताः। मम तृतीय विचारं सिख धर्मे गुरुः अति महत्वपूर्ण वर्तते इति। सिख शब्दस्य अर्थ शिष्य अति। सिख धर्मे प्रभु सतगुर शब्देन संबोधितः। सतगुर अर्थात तद्गुरु यः सत्यः केवल सत्य अस्ति। सिख भक्ताः मन्यन्ते कश्चिदपि गुरुवेण विना प्रभुं न प्राप्तुं शक्नोति इति। गुरु अमरदासः गुरु ग्रंथ साहिबे अकथयत्, गुरु प्रसाद पाइये कर्म प्राप्ति होए इति। अर्थात केवलं गुरु कृपया एव कश्चित् प्रभुं प्राप्तुं शक्नोति। वैष्णव धर्मे अपि गुरुः अति महत्वपूर्णः अस्ति। अहम् अद्य ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्री गुरुवे नमः इति श्लोकं पठित्वैव अप्रारम्भम्। महाभारते अपि अर्जुनम् एक गुरोः आवश्यकता अस्ति, तर्हि च तस्य गुरु स्वयं भगवान् श्रीकृष्णः आसीत्। कृष्णाष्टके अपि कृष्णं वन्दे जगद्गुरुम् इति कथयित्वा श्रीकृष्णः जगद्गुरु रूपे संबोधितः। अतः गुरुः अति महत्वपूर्ण अस्ति सिख धर्मे वैष्णव धर्मे चापि, यतः वस्तुतः गुरु कृपया विना प्रभु प्राप्ति अति दुर्लभा अस्ति। अद्य श्री अरविंद शर्मा महोदयस्य कृपया अहं गुरु ग्रंथ साहिबस्य विश्वे प्रथम संस्कृत लिप्यन्तरं रचयामि। भारतदेशे कश्चित् पुरुषः अस्ति यः एतं महाग्रन्थं संस्कृते अनुवादं करोति। अत्र अहं तस्य हस्तलिखितकार्यं सङ्गणकयन्त्रे टङ्कनं करोति। अहम् अति गर्वितः अनुभवामि यतः मम एतत् सौभाग्यम् अस्ति यत् एतस्मिन् सुकार्ये मम अपि किञ्चन भागम् अस्ति। एतेन कार्येण अहं गुरुग्रन्थ साहिबस्य विषये अधिकज्ञानम् अपि प्राप्नोमि। यदा यदा अहं गुरुग्रन्थ साहिबं पठामि तदा तदा माम् एतत् प्रतीतं भवति यत् अहं किञ्चन वैष्णवशास्त्रं पठामि। अतः एव अद्य एतत् मम इष्टविषयम् अपि अस्ति। आशा करोमि यत् भवद्भिः एषः प्ररोचितः। अन्ते कृपया क्षमस्व मां यदि मम संस्कृत व्याकरणं पूर्णरूपेण उचितं नास्ति। सधन्यवादः। अहं भवत्सेवकः शुभं सिंहानी। प्रयत्नं करोमि। गुरुग्रन्थ साहिबे इदानीं रामस्य कथाः वर्तन्ते, अनन्तरं कृष्णस्य कथाः वर्तन्ते। तत्र किन्तु सिद्धान्तः तत्र सनातनधर्मवत् इत्युक्ते तत्र आस्तिकचिन्तनाय वेदानां प्रामाण्यम् इति वर्तते वा, अथवा तत्र सर्वं भिन्नम् इत्युक्ते तत्र वेदस्य अङ्गीकारः तत्र नास्ति? गुरुग्रन्थ साहिबे
वेद प्रमाणं स्वीक्रियते न वा? वेद भेद प्रमाणित ठीक वेद प्रमाणित अद्वैत अद्वैत बात गुरुगत साहब अच्छा can I reply in English? Does Guru Granth Sahib basically Except Vedas or not? Yeah. Well, as far as I've read, I haven't read the complete Guru Granth Sahib, but from what I've read so far, a couple of, I think, first few pages, more than a few, I don't know if it accepts Vedas directly. It does credit Vedas, Guru Nanak Dev Ji, especially him, out of all the gurus, talk about Vedas. But for me, it's more of a bhakti shastra, because whenever I read it, all he's asking for is mercy of Satguru or Vaheguru to give him the mercy of the name, and that's mostly what it is talking about. So I'm entirely not sure if it's actually if it's contrary to Veda or if he's accepting Veda or directly or indirectly, but it does acknowledge the bhakti aspect, and from what I understand about Guru Granth Sahib and even my upbringing, it's entirely actually a bhakti text. There are very hardly few rules. There are actually no rules or regulations. It's so Guru Nanak Dev Ji is actually asking for mercy himself, and his successors, they are saying how Guru Nanak Dev Ji has been blessed, and we want to be blessed like him. So how he has been asking, we want to be blessed and have that taste of the name, and because there's a high emphasis in Guru Granth Sahib about the name, so we want to get that naam as well. So I wouldn't be able to answer that question just because I don't think I have the entire knowledge. I haven't read it. But I would say, I mean, if they're talking about their goal is the name, to me, in my opinion, it seems very, it goes in with the Vedic philosophy as well. And I personally don't think it's contradictory to Vedas. गंभीरः प्रश्नः वेद प्रामाण्यं तत्र अस्ति न तस्तु वेद प्रामाण्यस्य कः अर्थः आदौ तत्र द्वौ पक्षौ प्रथमः यत् वेद कस्मिन् विषये प्रामाण्यं वेदस्य कस्मिन् विषये प्रामाण्यम् अस्ति तर्हि मोक्षविषये अस्ति एतत्तु अस्माभिः ज्ञायते स्वीक्रियते किन्तु यदि सूक्ष्मतः दृश्यते तर्हि धर्मविषये वेदस्य प्रामाण्यं मोक्षविषये पश्चात् धर्मविषये यत्किञ्चित् अतीन्द्रियमस्ति अप्राप्त्यर्थवत् यत्किञ्चित् इन्द्रियैः पश्चात् तर्कैः ज्ञायते तत्र वेदस्य प्रामाण्यं तर्हि इतस्थानं केन विषयेन भजते यत् इन्द्रियेभ्यः न प्राप्यते तर्हि मोक्ष पश्चात् धर्म तर्हि एवमपि शक्यते यदि केनापि दर्शनेन वेदः मोक्ष विषये न स्वीक्रियते यथा वैशेषिकैः पूर्वस्मिन् रूपे परस्मिन् रूपे यदा न्यायेन सङ्गतं तत् शास्त्रं तदा स्वीकृतम् आदौ न किन्तु धर्मविषये स्वीकृतं तर्हि वेदप्रामाण्यात् कः आशयः उभयतः स्वीकृतिः अथवा मोक्षविषये केवलम् अथवा धर्मविषये केवलम् अपरपक्षः स्वीकृतिरिति वेदस्य स्वीकरणं पश्चात् वेदस्य प्रामाण्यस्य स्वीकरणम् अत्र भेदो विद्यते वेदस्य स्वीकृतिः शक्यते वेदस्य प्रामाण्यस्य स्वीकृतिर्विना अस्माकं परम्परायां भेदो विद्यते वयं तस्यामेव परम्परायां स्थिताः तस्मात् अस्माभिः स्वीक्रियते प्रामाण्यमस्ति तत् दार्शनिकं ये कर्म उपासना ज्ञान
प्रस्थानत्रय। तो प्रस्थानत्रय तो ये जो ये गुणग्रंथ सार है, इसमें भक्ति भी है और ज्ञान भी है। आपे रसिया आपरस आपे रावणहार सर्वखल विदम इदम सर्वखल इदम ब्रह्म, उपनिषद वाक्य। सर्वखल इदम ब्रह्म आपे रसिया आपरस आपे रावणहार, इस अर्थ इसका भाष्य। पंच ककार के कृपाण कछेरा केश, कृपाण कछेरा केश, कंगा एंड कछेरा, कंगा, कच्छा और कृपाण कड़ा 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 कड़ा। ये पंच। अपरा पक्ष अपरा प्रश्न सिख निकर, सिख निकर, सिख को बनाने के लिए 5 चीज चाहिए। अच्छा, ये उदाहरण the extract which you gave regarding Vaheguru, in that Krishna is shown as appearing in Treta Yuga. Dwapar. But he put Dwapar Yuga before Treta. That's the only thing. But he mentioned Dwapar, Satgur, Har Krishna, Ha, Hari Hari Nam. But he put that before Treta, so that I was confused. Krama, yeah. But he mentioned the yeah. सिख इति शब्दस्य अर्थः शिष्य, शिष्यात् संजातः इति बहुभिः स्वीक्रियते। गुरुनानकः प्रथमः गुरुः, दशमः गुरुः तु ते। गुरु गोविंद सिंह, एकादश गुरुग्रन्थ साहिब जीवितः गुरु इति मन्यन्ते। तर्हि केन गुरुणा रचितं गुरुग्रन्थ साहिब? गुरुग्रन्थ साहिबे अनेक गुरूणां वाणी अस्ति। संकलनं पंचगुरु रामदास अर्जुन देव वा अकरोत्। तो गुरु अर्जुन देव पूर्व अनेक गुरुवाणी, कबीरवाणी अपि अस्ति, केवलं गुरुवाणी नास्ति, अनेक महापुरुषाणां 21 महापुरुष है, 21 महापुरुष है, 21 महापुरुष है वाणी अस्ति। तत्र द्वे रूपे गुरुग्रन्थस्य। आदौ तु आदिगुरुग्रन्थ। आदिगुरुग्रन्थः श्री अर्जुन देवैः रचितः, संकलितः न रचितः। मन्ये तत्र भवतामपि इनकी जीवनी हमारा ऐसे है कि ये जो थे ना गुरु नानक जी, ये संतों के जो वचन थे, जैसे रविदास थे और जैसे ये बुल्ले शाह थे और जैसे ये नामदेव थे, ऐसे संत जो हुए बहुत से सारे, उनके जो भजन थे, उनकी जो कविताएं थी, वो लिखते जाते थे अलग अलग कॉपी पर। फिर बाद में उसका संकलन जो है रामदास जी। कस्मिन् भाषायां? गुरुमुखी भाषायां लिखितः। लिपि अपि गुरुमुखी। पंजाबी भाषायाः भिन्नः। पंजाबी भाषा भिन्नः, यतः गुरुमुखी भाषायाम् अनेक संस्कृत शब्दाः सन्ति, पंजाबी भाषा अनेक उर्दू शब्दाः अपि सन्ति। तर्हि तदादिग्रन्थः यत् अर्जुन देवैः संकलितः। पश्चात् गुरु गोविन्दैः लिपिः अपि भिन्ना। लिपि अपि भिन्ना अस्ति, देवनागरी नास्ति, भिन्न लिपि, तत् नाम गुरुमुखी अपि अस्ति। खड़ी भाषा बोलते हैं, ग्रामीण भाषा। पंजाबी लिपि गुरुमुखी से। किन्तु शब्दाः अद्य यदि वयं पंजाबी भाषायां वार्तालापं कुर्मः, अनेक उर्दू शब्दाः सन्ति, किन्तु गुरुग्रन्थ साहिबे अनेक संस्कृत शब्दाः सन्ति। सिंधी भाषायाः लिपिः? सिंधी भाषा? उर्दू लिपि। अहं न जानामि। उर्दू लिपिः एव सिंधी भाषा। अरबिक लिपि। अहं सिंधी नास्मि।
तर्हि पश्चात् गुरु गोविन्दैः तत्पश्चात् अन्यगुरुभिः यत् कृतमस्ति यत्किञ्चित् तत्र सम्मेल्य गुरुग्रन्थ साहिब इति एकं दत्तम्। अहं मन्ये यत् गुरु गोविन्दतात् पूर्वं मह्यं तु एतत् धर्मं वैष्णवधर्मम् अस्ति, किन्तु गुरु गोविन्दस्य पश्चात् पंचक ककार रचयत् इंस्टिट्यूशन परन्तु तत् पञ्चककाराः तत् पूर्वं न आसन्। न गुरु गोविन्दैः स्थापितः। गुरु गोविंद सिंह खालसा गुरु खालसा गुरु गोविंद सिंह अकथयत् खालसायाः रचना करोत् सः, यतः अनेक युद्धाः सन्ति, ज्येष्ठपुत्र सर्व केशधारी हिन्दू इति अपि वदन्ति। परिवारे उत्तरभारते प्रथमः पुत्रः तु तस्य केशकर्तनं न भवति, केशधारी हिन्दू इति वदन्ति, परन्तु सः तु सिक्खमत कल्सा पन्थ मध्ये तस्य आचरणं भवति। अनुजः हिन्दू भवति, तर्हि तथा कुटुम्बे अपि मिश्रणम् आसीत्। परन्तु अद्यत्वे किम् अभवत्, कालक्रमेण न वयं सर्वे भिन्नाः, अत्र अस्माकम् एतत् सम्बन्धः एव नास्ति इति कथ्यन्ते, जनैः तत् कथ्यते, परन्तु आरम्भे तथा न आसीत्। तर्हि दर्शनानि तथैव भवन्ति किल, दर्शन आरम्भे तु तत्त्वविचारः इति प्रारभ्य कालक्रमेण केनापि गुरुणा यदा शिष्याः संकलिताः भवन्ति, तेषां यदा संख्याः वर्धन्ते, तर्हि ते भिन्न मतवादिनः, तेषां तत्र एतेन सह सम्बन्धः अपि नास्ति इति ते कल्पयन्ति किल। संस्थाकरणं यदा भवति, इंस्टिट्यूशनलाइजेशन, तत्पश्चात् एतत् सर्वम्। अद्यत्वे तु कदाचन अन्तर्जालेषु मया दृष्टम् अथवा विवादेषु सिक्खमतस्य एतत् सर्वं तु हिन्दुमतस्य सनातनधर्मस्य द्वयोः भेदः बहु वर्तते, द्वयोः सम्बन्धः एव नास्ति, वयं सर्वे भिन्नाः, अस्माकं देशः अपि भिन्नः इति तथा वादं कुर्वन्ति जनाः। परन्तु तत्र यदि वयं चरित्रं पश्यामः तर्हि प्रारम्भः तथा नासीत्। साम्प्रतं ख्रिस्तधर्म यहूदीधर्मयोर्मध्ये भेदो विद्यते, किन्तु पॉल इत्याख्यः विश्वविश्रुतः ख्रिस्तधर्म प्रशास्ता पॉल, सेंट पॉल, स्वस्मिन् काले सेंट पॉल यहूदी आसीत् अथवा ख्रिस्त अनुयायी आसीत्, तत्र भेदः कर्तुं न शक्यते। यतस्तु भेदः नासीत्, तदा तु क्रिस्तवधर्ममेव तत्समये तत्काले कोऽपि यहूदी यः ख्रिस्तानुयायी भवति तद् न यहूदीधर्मं त्यजति स्म। तत्काले अन्य यहूदिभिः अपि स्वीक्रियते स्म, सा यहूदी अस्ति, पश्चात् तदिष्टदेवता सति, किन्तु एतत् पश्चात् ईशायाः चतुर्थे शतके ईशा पश्चात् चतुर्थे शतके एतत् सर्वं रोमदेशस्य वैवर्धते। यदा ख्रिस्तधर्मः रोमक रोमक शासकैः स्वधर्मरूपेण स्वीक्रियते। तदनन्तरं तर्हि एवमेव एकस्मिन् काले हिन्दू सिखयोर्भेदो न भवेत्, तस्मिन् काले भवेत्। रञ्जितसिंह महाराजस्य संस्थाने तथा जातं किम्, अथवा यतः तदा एव सिक् शासनकालः सञ्जातं पञ्जाब प्रदेशम् उपरि ब्रिटिश् विजय पश्चात्।
तर्हि 18 शतके तैः विशेषरूपेण भेदः कृतः यतस्तु सिखैः साहाय्यं कृतं वृक्षाणां देहली विजये प्रथम स्वतंत्रता संग्रामे तस्मिन् प्रसङ्गे तेषां तर्हि तद् उपकाररूपेण विशेषोपकारित्वात् सिक्खानां तेषां कृते विशिष्टं स्थानं दत्तं सेनायां। तर्हि भारतीय संख्यायां सिक्खानां संख्या किं भवेत्? 1% 2 अथवा 3%, किन्तु ब्रिटिश सेनायां 20% सिक्खा। तर्हि एतत् मन्ये एतादृशैः कारणैः एतादृशः भेदः सञ्जातः इति इतिहासज्ञाः तर्हि एवं प्रकारेण इतोपि शतवर्षेभ्यः अनन्तरं श्रीधर्मः बाबाधर्मः इति भवितुमर्हति वा? तत्तु सर्वम् अनुयायिनाम् अधीनमस्ति। यदि अनुयायिभिः कथ्यते यद् वयं हिन्दुधर्मानुयायिनः तदा ते हिन्दुधर्मानुयायिनः, यदि ते मन्यन्ते यद् वयं न हिन्दुधर्मानुयायिनः तत्र अद्यत्वे तेषां यद्यपि गुरुः तथा न वदति परन्तु शिष्यकोटिभिः तथैव उच्यते। एतत् सर्वं तु धार्मिकविषये नास्ति, वयं सर्वं तु तत्र स्पिरिचुवल् एतत् सर्वं तत् इतिहासाधीनमस्ति। किं भविष्यति परिस्थित्यधीनं भविष्यति। थैंक यू। साम्प्रतम् अपरः छात्रः श्री आदित्य भट्टाचार्यः अत्र भवान् अत्र विद्यते, तर्हि तत्र भवन्तं तत्र आगन्तुं प्रार्थयामि। तत् भवान् कर्णाटकसङ्गीतेन अस्माकं मनांसि रञ्जयिष्यति।
वन्दे श्यामहिमसौमार्यां सौन्दर्यानन्द सम्पत्कामेशां श्यामहिमसौमार्यां सौन्दर्यानन्द सम्पत्कामेशां तरुणिमां तरुणापूरां मातजनकल्लोललोचनां वन्दे नकमुकमुकरितवीणां नादरसास्वाद नवनवो लाशो नकमुकमुकरितवीणानादर सास्वाद नवनवोलाशो मुखमम्पमोत इतुमामुक्त ताटङ्कमुक्त हसितो ते मुखमम्पमोत इतुमामुक्त ताटङ्कमुक्त हसितो ते सरिगमपदनिरतां तां वीणां शङ्क्रान्तक्रान्त हस्तां तां सरिगमपदनिरतां तां वीणां शङ्क्रान्तक्रान्त हस्तां तां शातां मृदुल स्वातां कुचवरतां तां नमामि शिवकान्तां शातां मृदुल स्वातां कुचवरतां तां नमामि शिवकान्ताम् अवडुततकटितचूर्णीं ताडिदतालीं पल्लाश ताटङ्काम् अवडुततकटितचूर्णीं ताडिदतालीं पल्लाश ताटङ्काम् वीणावादन वेला तम्बिदशिरसं नमामि मातङ्गीं वीणावादन वेला तम्बिदशिरसं नमामि मातङ्गीं वीणारवानो शङ्कं विकचमुकाम्बोजमाधुरीं लिङ्गं तरुणापूरतरङ्गं कलये मातङ्गकन्यका पागं मणिपङ्कमेचकाली मातङ्गीं नौमि सीता मातङ्गीं मणिपङ्कमेचकाली मातङ्गीं नौमि सीता मातङ्गीं यौवनवनसारङ्गीं सं
भरणो नवरत्नमाल्य मेधाविरचित मातङ्ग कन्यका भरणं या पठति भक्तियुक्ता स्तभवे त्वागीश्वर साक्षात् Professor Sharma just, my Sanskrit is not good enough to conduct a speech, but Professor Sharma asked me to say a few words with regards to this song that I just sang. Based on what I have learned from my gurus, I currently am taking classes with Shri Alathur Venkatraman, who is the son of one of the Alathur brothers. They were a famous singing duo from the 40s and 50s. Based on what I have heard, this is what we call Shamla Navratnamala. And I believe this has been composed by Sri Adi Shankara, who we all know. And it is what we call a raga malika in classical music. So it is composed of several different ragas. It starts off with ragam Hamsadhani, Saveri, then I think Kedara Gaude, Hemavati, what else comes in it? Athana, Kuntala Varadi, Hindolam. There are 9 in total. Shri Ragam and Suruti. These are some of the ragas that come in here. And from what I understand, this composition was tuned many years ago by the grandfather of my guru, Shri Alathur Venkatesh Iyer, who used to live in Tanjavur area of Tamil Nadu, and it has been passed down to me, and I'm very happy that I could share it with everyone. Was he one of the brothers, Alathur brothers? Father of The father of the person who tuned the song was the father of one of the Alathur brothers. Yeah. Thank you. Thank you very much. साम्प्रतं मया किञ्चित् वक्तव्यं भवति तर्हि तस्मात् प्राक् किं 15 कलासु विश्रामकाले इष्यते अथवा साधु अस्ति साधु तर्हि अहं किञ्चित् वक्ष्यामि मुख्यः विषयः अस्ति तुलनात्मक धर्म मीमांसायाः स्वरूपम् तर्हि अस्मिन् विषये किञ्चित् उद्धं सञ्जातमस्ति भारते श्री गोविंद चंद पांडे इति नाम्नः विद्वान् आसीत् गतवर्षे दिवङ्गतः तर्हि तत्र भवता एकस्मिन् ग्रन्थे अल्पाकारे ग्रन्थे यस्य नाम अस्ति एकं सद्विप्रावुद्धावन् तस्मिन् ग्रन्थे संस्कृतभाषायाम् आधुनिक तुलनात्मक धर्म मीमांसा या सारांशः प्रस्तुतः विचित्रमस्ति यत् तुलनात्मक धर्म मीमांसा कंपैरेटिव रीजनिंग पूर्व शताब्द्याः भवेत्
द्विशतवर्षपूर्वं प्रादुर्भूतम् एतद् विज्ञानं तुलनात्मकधर्ममीमांसा इति नाम्ना निर्दिष्टम्। किन्तु यस्मिन् मुख्यानि नामानि सन्ति मैक्स् म्यूलर्, मैक्स् वेबर्, डर्कहाइम, एमिली डर्कहाइम, कार्ल मार्क्स्, कीर्केगार्ड, बार्ट, तादृशानि बहूनि नामानि सन्ति। सर्वं नवीनमस्ति, किन्तु संस्कृतभाषया तस्य सारांशः संस्कृतशब्दैः वस्तुतः। तर्हि मया तस्मात् एतत् सङ्कलितमस्ति यत् केषु विषयेषु तद् भवता किं प्रक्षिप्तं। तर्हि ध्यानबिन्दवः इति शीर्षकेन तत् कथयामि। प्रथमं ध्यानबिन्दुः तुलनात्मकधर्ममीमांसायाः स्वरूपं किमस्ति। तुलनात्मकधर्ममीमांसा किमस्ति, कम्पेरिटिव् रिलिजन् किम्, अथवा साम्प्रतं वर्ल्ड् रिलिजन् इति कथ्यते, अथवा हिस्ट्री आफ् रिलिजन् इत्यपि कथ्यते, जर्मन् भाषायां रिलिगियोन् विशेषात् इति कथ्यते। एतत् भवान् लिखति परम्परागमात्, परम्परागतात् आगमात्, तदानुशास्त्रात्, तदनुषंगी दर्शनाच्च भिद्यते तुलनात्मक दर्शन, धर्मदर्शनमिदं। परंपरा प्रसिद्धं धर्म परिशीलनं, धर्म परंपरा विशेषमेव विषयीकरोति, किन्तु तुलनात्मकाध्ययनं नाना धर्म संप्रदायान् स्तुलयति। नाना धर्म संप्रदायान् स्तुलयति। सदिशा असदिशता असदिशतातया, सदिशा असदिशतया, ऐतिहासिकतया च व्यवस्थितं सर्वधर्मसङ्ग्रहं विषयीकरोति। दार्शनिक आलोचनस्य एतत् नवीनमस्ति। एवं च तुलनापुरस्सरं धर्मविषयकं दर्शनं तुलनात्मक धर्मदर्शनम् इति प्रतिपत्तव्यम्। यथा नवीनं कलादर्शनं, फिलासफी ऑफ आर्ट, अथवा राजनीतिदर्शनं, फिलासफी ऑफ पॉलिटिक्स और कंपैरेटिव पॉलिटिक्स, नैक परंपरा संगृहीत विषय, तथैव धर्मदर्शनमपि नवीनं। विश्वतोस्य वृत्ति, स्वतंत्र प्रज्ञात्मिका च प्रवृत्ति। तुलनात्मक धर्म मीमांसायाः स्वरूपम्। तर्हि द्वितीयः ध्यानबिन्दुः धर्म इति किम्? तर्हि अत्र विशेषः अस्ति अस्मिन् विषये। यद् दृष्ट्या श्रीपाण्डेयमहाभागः व्याकरोति मीमांसा, तर्हि तत्र धर्माणां सम्प्रदायस्वरूपं तेन पुरस्क्रियते। ये अस्माभिः धर्मा इति कथ्यन्ते ते वास्तविकरूपेण सम्प्रदायः इति ज्ञातव्यः। यथा कोऽपि विश्वधर्मसदृशः कोऽपि विचारः स्यात्, तर्हि तद्दृष्ट्या सर्वे धर्माः सम्प्रदायाः विश्वदृष्ट्या। तद् एवं कथयति, ननु कः पदार्थो धर्मो नाम, कश्चोपायस्तदधिगमाय इत्ययोगद्वयमपि
अन्योन्यापेक्षम् अर्धविगलायमानम् तर्हि तत्र परम्परावाहिनी शब्दव्यवहारे संप्रदाय एव प्रथमतः समालोचनीयः धर्मशब्दार्थ निर्धारणार्थ यथा समुच्चारिते धर्मशब्दे कोऽपि ख्रिस्तानुयायी स्मरेत् स्वधर्म प्रवर्तकम् शूलारोपिताकारं क्रूसिफाइड संवेतोपासनागारं चर्च गोलार्धं शिखरं गगनोन्मुख विहित संधानमिव शरानीकाव निभम स्टीपल चर्च मध्ये नूतन नियमावलिखितं पुस्तकं न्यू टेस्टमेंट नूतन नियमावलिखितं पुस्तकं त्रैतं वा सिद्धान्तं ट्रिनिटी विश्वजन्यस्य संदेशं विश्वजन्यस्य प्रेरणा पर प्रहार सहनशीलतायाः turn the other cheek सैव ख्रिस्तानुयायी हिंदू धर्म इति श्रुत्वा स्मरेत् प्रयागे कुंभ पर्व कीदृशं बहुजन सम्मर्दं दिग्वासोभिः साधुभिः समाकीर्णं कीर्तनानुनादितं स्मरेत् वा नाना हस्तपाद मस्तकादि विचित्रितानि देवता चित्राणि चित्रीयमाण चेताः बहु देववादं वा स्पृश्यापृश्य विवेक वैषम्य विस्तारं वा एवं हिंदू धर्मं दृष्टिपथम् आगच्छति अद्भुत वेशान् योगिनः तापसांश्च सर्वं कुंभ पर्वणि एवं च नाना धर्मानुयायिनः स्वधर्मं परधर्मांश्च भिन्नं भिन्नम् एव विजानन्ति ख्रिस्तानुयायिषु कृष्ण सुगतानुयायिषु बुद्धस्य शास्त्र धर्म संघात्मकं प्रसिद्धमेव त्रिरत्नं शास्त्र धर्म संघ ख्रिस्तानुयायिषु सुगतानुयायिषु मुहम्मदानुयायिषु तादृशे संघाभावेपि संघो नास्ति मुस्लिम धर्मे किन्तु किमस्ति सन्यत्र कानुयायी समवायात्मकस्तु संघ एव यद् मौलवीभिः संचाल्यते तत्सर्वं सन्यत्र कानुयायी समवायात्मको उम्मा संघ एव हिंदुषु वेदैः वर्णाश्रम व्यवस्थया कर्मकांडेन विविधैः कर्मकांडेन चिरं लक्ष्यते स्वधर्मः पश्चात् तथैव च हिन्दुधर्मस्य विवरणं लक्ष्यते वा लभ्यते अल्परूनीकृत एकादशे ख्रीस्ताब्दशतके 11th century षोडशे 16th century अबुल फजल कृत एनी अकबरी सप्तदशे शतके अबुल फजल कृत एनी अकबरी सप्तदशे शतके दबिस्तान मजाहिब इत्याख्ये प्रसिद्धे ग्रन्थे एकेन एतद् अन्योपासके जोरोस्ट्रियन् मोबिद नामा कोऽपि आसीत् तेन अस्य ग्रन्थस्य रचना कृता दबिस्तान मजाहिब इति प्रसिद्धः स जनः सत्यान्वेषी आसीत् तर्हि येन धर्मेण एवं
कथ्यते यत् अत्र सत्यं विद्यते तत्सर्वं ते अधीतं पश्चात् तस्य सारः ग्रन्थे। तर्हि स्वधर्मस्य हिन्दुधर्मस्य मुस्लिं धर्मस्य क्रिस्तियन्धर्मस्य चित्रग्रन्थः। तर्हि तत्र पश्चात् ख्रिस्तानाम् 18 शतके 18th सेञ्चुरि तर्हि आबे डूबा नाम्ना एकः फ्रेञ्च् भाषी पाद्री फ्रान्स्तः भारतम् आगतवान्। तर्हि तत्पर्यवेक्षकेण विविधाचारसमुदाचारविशेषैः हिन्दवो वर्णिता एव एवं हिन्दुधर्मस्य वर्णनं प्राप्यते। तर्हि धर्म इति प्रतिबरोसिकमस्ति तृतीय ध्यानं दत्तु धर्मस्य बाह्यान्तर्भेदस्य स्वरूपं श्रोतव्यं भवति। मानवीयत्वाद् अस्ति धर्मस्य पक्षद्वयम् आन्तरो बाह्यश्च। मानवीयत्वात् मनोवाक्काय कर्माणि त्रीणपि व्याप्नोति धर्मम् एकस्याप्यन्यथात्वे मिथ्यात्वमाविशेत ततिरद्वयम्। मनस्येकं वचस्येकं कर्मण्येकं महात्मनां। पश्चात् तत्सर्वम् अन्यत् दुरात्मनां। तर्हि मनोवाक्काय कर्माणि त्रीणपि व्याप्नोति धर्मम् एकस्याप्यन्यथात्वे मिथ्यात्वमाविशेत ततिरद्वयम्। धर्मस्य तत्त्वतो भावतश्च सत्यनिष्ठां मन्यमानाः पुरातनवर्तिनश्चिन्तकाः विचारकाः तस्य ज्ञानपक्षं प्रायेण प्रधानं स्थापयन्ति। आधुनिकाः बहवः अनास्थावन्तः वैज्ञानिकाः बाह्यं सामाजिकरीत्या निबोधितं पक्षं प्रधानं ज्ञानपक्षं तत् गूढम् अवधारयन्ति। पुरातनवर्तिनश्चिन्तकाः ज्ञानपक्षं प्रधानं मन्यन्ते कर्मपक्षं गौणम्। आधुनिकाः कर्मपक्षं प्रधानं मन्यन्ते ज्ञानपक्षं गौणम्। ते धर्मस्य तत्त्वम् आधुनिकाः सामाजिककृत्येषु पश्यन्ति न तत्त्वज्ञाने। साम्प्रतं गुरुचन्द् महापाण्डे महाभागे स्वकीयमतं स्थाप्यते। तथापि असन्दिग्धं पक्षद्वयवत्वं धर्मस्य उभौ द्रष्टव्यं न चेमं पक्षौ पृथक् पृथक् सम्यक् विवेचना तत्रायं निभारणीयो दृष्टान्तः। अयं दृष्टान्तः दीयते। अस्ति विश्वविश्रुतस्य कथाकारस्य शरच्चन्द्र चट्टोपाध्याय इत्याख्यस्य प्रसिद्धः लेखकः बङ्गभाषायाम् अस्ति। विश्वविश्रुतस्य कथाकारस्य शरच्चन्द्र चट्टोपाध्यायस्य काचित् कथा शेषप्रश्न इत्याख्या ग्रन्थस्य नाम शेषप्रश्न। तत्र नायिका शिवानी नाम्ना तर्कनिपुणा नास्तिक्यप्रवीणा च ये आस्तिक्यं युक्तिभिः प्रतिपादयन्ति तान् सा पटु खण्डयति। तर्कस्य प्रतितर्कजनकत्वात् अप्रतिष्ठत्वं तर्कस्य अत्र विशदं निदर्शितं कथाकृतः। न तर्कमात्रेण सत्यं ज्ञातुं शक्यते तथैव प्रतितर्कः तर्कम् उपस्थापनीयो भवति। प्रतितर्कः पश्चात् किं भवति कथायाः अन्ते सा नायिका कञ्चित् पुरुषं पश्यति यो न विवदति।
शास्त्रेषु उदासीनः किंतु परार्थे त्यजति स्वकीयां तनुम् अनायासेन। तस्य आत्मत्यागस्य वृत्तान्तं विज्ञाय शिवानी तस्य निष्ठाया महिमानं बुद्ध्वा आत्मनस्तर्कगतिलां मतिं तुच्छामवैत्। ततः हृदयनीतं धर्मस्य तत्त्वं कर्मणे स्फुटं प्राकाशयति। विनोबा भावे इत्याख्या महात्मानो प्रब्रुवन् चलं कर्म क्षालयति चित्तं जलमिति। एतदेव विपरीतेनापि दृष्टान्तेन शक्यं प्रकटयितुम्। तर्हि अत्र साम्प्रतम् अन्यस्य ग्रन्थस्य उदाहरणम् अस्ति। फॉस्टर इत्याख्यस्य प्रसिद्ध आङ्ग्लकथाकारस्य कापि कथा पैसेज टू इंडिया, भारत यात्रा इत्याख्या। तत्र गॉडबोले इत्याख्यः कोऽपि पुरुषः वेदान्तसम्मतां वाचं कुर्वाणोऽपि न स्वचारित्र्ये कांचिदपि उदात्तान् गुणान् प्रकटयति। वेदान्तसम्मतां वाचं कुर्वाणोऽपि न स्वचारित्र्ये कांचिदपि उदात्तान् गुणान् प्रकाशयति। तेन मिथ्याचारस्य गन्धस्ततो लभ्यते। मिथ्याचारः एतादृशमेव गन्धं बहवो वीक्षकाः आधुनिकाः धार्मिकमन्दिषु लभ्यमानास्तत्र विजहति विश्वासम्। एतेन उभयविधा अपि अन्तर्ग्राहकाः परीक्षकाः प्रत्यादिष्टाः। अन्तर्ग्राहकाः एक्सट्रीमिस्ट्, उभयविधा अपि अन्तर्ग्राहकाः परीक्षकाः प्रत्यादिष्टाः। रिफ्यूटेड शास्त्रमात्रं प्रतिपन्ना आचारमात्रं वा। धर्मः आचारमात्रमस्ति अथवा शास्त्रमात्रमस्ति। उभयविधा अपि अन्तर्ग्राहकाः प्रत्यादिष्टाः। संप्रदाय लब्ध श्रद्धा बुद्धिपूर्वा अर्थैषणः धर्मः इति धर्मस्य प्रथमं लक्षणं शक्यते। संप्रदाय लब्ध श्रद्धि बुद्धि श्रद्धा एतत् धर्मस्य स्वरूपम्। तर्हि चतुर्थाध्यायबिन्दुः अस्ति। इदमपि मन्ये मनोरञ्जकं भवेत्। यत् धर्माणां संस्कृतीनां च का सम्बन्धः, तदा तेषां सम्पर्के किं भवति। आदिमयुगे प्रविभक्तासु अपि जातिषु संकरस्तासु प्रावर्तते एव। सभ्यतोदये प्राथमिक साम्राज्य का एज ऑफ एम्पायर्स, अर्ली एज ऑफ एम्पायर्स, पृथक पृथक धर्म प्राणाः संस्कृतयः प्रादुर्भूः। संस्कृतयः किन्तु धर्म प्राणाः संस्कृतयः प्रादुर्भूः। स्वस्य विशेषं सोद्योगमरक्षन् वयं विशिष्टाः। एकतो यद्यपि शिल्पोपकरणेषु विलाससाधनेषु शस्त्रास्त्रेषु परस्पर संपर्कात् अन्योन्यभावनं प्रवृत्तं, तथापि अपरतो भाषा संस्कार विना भाविनो भावः। भाषा संस्कार परस्पर अज्ञानं दुःसम्प्रेष्या एव स्थिताः। एवं च प्राचीन काले धर्माः अथवा धर्माणां परिभागाः संस्कृति भेद अनुयायिनो संस्कृत भेदानुविधायिनो दृश्यन्ते। एतत्तु प्राचीनकाले, अति प्राचीनकाले। पश्चात् किं भवति? सौगतं शासनं,
बुद्धिज्म सर्वोत्तम शासनं प्रथमतः जातीयं राष्ट्रीयं च सीमाबन्धनं भित्त्वा राष्ट्रीयं नेशन जाति कम्युनिटी सर्वोत्तम शासनं प्रथमतः जातीयं राष्ट्रीयं च सीमाबन्धनं भित्त्वा देशान्तरेषु शान्तिपूर्वकं प्रसादकानां प्रयत्नाः प्रसादक इति मिशनरी बौद्ध शब्द मिशनरी प्रसादक प्रसादकानां प्रयत्नैः प्रसारमभवत् तत्तत् भाषा स्वीकारेण तत्तद्देशस्य पश्चात् उपासकानां कृते स्वकीयं शीलविधानं विवर्ज्य तत्तत् समाजविधानस्वीकारेण यदि चीन मध्ये चीन विधान स्वीकारेण जापान मध्ये जापान विधान स्वीकारेण ख्रिस्तीय शासन ख्रिस्तीय क्रिश्चियन तथैव भुवि प्रासरत् किन्तु न शान्त्या न अन्य संस्कृति स्वीकारेण मोहम्मदीयं शासनम् अरब साम्राज्य समकालमेव अरब एम्पायर विजयश पताकेव सर्वत्र स्थापितः। एते त्रयो धर्माः नाना जातिषु संस्कृतिषु च प्रसारं लम्बाना अपि नाना जातिषु संस्कृतिषु स्थानपाके सिद्धांत दृष्ट्या आचारोपासना दृष्ट्या च स्वस्व वैशिष्ट्यं तत्तत् संस्कृतिषु न व्यलापयन्त रक्षितवन्तः। एवं अन्यदपि अस्ति तत् धर्माणां संस्कृतीनां च सम्बन्धः। पाण्डे महाभागस्य पुस्तकात् एतत् क्रियते। तुलनात्मक धर्म मीमांसा इति तस्य पर्यायः तुलनात्मक धर्ममीमांसा केवलं 200 वर्षेभ्यः तदेवमस्ति इदं कार्यं प्रचलत्। अष्टादश शताब्दे पश्चात् मैक्स मुलर एव तस्य तत्र मध्यभागे शताब्दे मध्यकाले तर्हि यदा डार्विन आदयः यदा सञ्जाता तस्मात् कालात् प्रारभ्य एषा धर्माध्ययनपद्धतिः प्रादुर्भूता। किमर्थं मुख्यतया डार्विन तु एवोल्यूशन् तत्र तस्य विरोधार्थम् एतदारब्धं न विरोधार्थं तत् किम् आसीत् तत् साधु प्रश्नः यतस्तु विकासवादः विकासवादः तर्हि विकासवादे ये परिणामाः डार्विन महोदयेन प्राप्ताः ते कथं प्राप्ताः? नाना जातीनां स्पीसीस् तुलनापूर्वकं सर्वं कृतं। तत् मूले तुलना आसीत्। तुलनातः एतद् ज्ञातं यत् किं पूर्वमासीत् किं पश्चादासीत् एवं विकासक्रमः पश्चात् मूलान्वेषणं विकासान्वेषणं च तत् अध्येतधीनं प्रारम्भं। तर्हि तत्र कस्य महत्त्वमस्ति कस्य तत्त्वस्य महत्त्वमस्ति तुलनायां। तर्हि मैक्स् मुलर् आदिभिः तदेव गृहीतं यदि धर्मो विद्यते तर्हि विशिष्टाः धर्माः जातिस्वरूपाः तर्हि तेषां तुलनायाः अथवा धर्माणां तुलनां कृत्वा किञ्चित् नवीनम् उद्भाव्येत तत् तुलनात्मकः। तोलनप्रसङ्गे तत्र निस्सम्बन्धेन यदि तद् परीक्षणं क्रियते तर्हि एव तत्र ऑब्जेक्टिव् भवति अथवा तु तत्र परम्परा नैरपक्षेण
इत्युक्ते परम्परा नैकपक्षेण अहं हिन्दू किन्तु तत्र अहं भावना ग्राह्य परन्तु तत्तु वास्तविके वक्तुं शक्नुमः परन्तु तथा न भवति किल तत्र किमस्ति विकासवादे तद् भवितुमर्हति किमर्थं चेत् अन्येषां जन्तूनां सः पश्यन् अस्ति परन्तु अत्र मैक्स् मुल्लर् यतः तस्यापि अनेकाः कथाः वयं शृणुमः यत् जेसुइट् जनैः सः प्रेरितः अपरं च सः पोषितः यत् अस्य वेदानां विषये तत्र अन्ततो गत्वा तस्य अधमा स्थितिः एव सूचितव्या इति कापि तत्र वर्तते तर्हि यदि तेन तादृशेन तुलनात्मकधर्ममीमांसाकार्यं क्रियते तर्हि तत्र ऑब्जेक्टिविटी तस्य अपेक्षा नास्ति तत् किं सञ्जातं तत्र किं कृतं मोक्षमुररेण यद् आदौ तु भाषाशास्त्रे तेषां तत्र भवतां प्रमुखप्रयासः आदौ भाषाशास्त्रे आसीत् किमर्थं यत् इंडो यूरोपियन भाषासु ये शब्दाः प्राप्यन्ते ये शब्दाः प्राप्यन्ते तेषां तुलनया आर्यजातिधर्मस्य मूलस्वरूपं प्राप्तव्यम् इति उत्प्रेक्षा आसीत् किन्तु आर्यधर्म इत्येव पदं तेनैव रचितं तेनैव प्रथमतु एतत् ग्राह्यं भवति यत् बह्व्यः आर्यभाषाः इण्डो यूरोपियन् यूरोपीयाः भाषाः ताः भाषाः विश्वस्य विविधेषु प्रदेशेषु प्राप्यन्ते इतिहासक्रमेण तर्हि यूरोपे प्राप्यन्ते भारते प्राप्त तस्मादेव भायूरोपीयः शब्दः निर्मितः इण्डो यूरोपीय तर्हि एषा कल्पना आसीत् यदि एका मूल आर्यजातिरासीत् तज्जातीयाः विविधेषु देशेषु गताः पश्चात् तत्र भाषा विषये परिवर्तनं सञ्जातं तस्मात् विविधाः भाषाः भारते यूरोपे च तस्य सिद्धान्तः तथा एवं ते अद्यापि मूलरूपेण स्वीक्रियते विट्सलादिभिः एतत् स्वीक्रियते मूल भाषा आसीत् मूल भाषा आसीत् इण्डो यूरोपियन् तस्मात् भारतीय भाषा पश्चात् यूरोपीय भाषा प्रस्तुता किन्तु मोक्षमुररस्य मनसि किम् आसीत् यत् आर्यजातेः मूलधर्मस्वरूपं किम् आसीत् तत् प्रापणीयम् तर्हि तद्विषये मोक्षमुराचार्यैः आविष्कृताः सिद्धान्ताः संक्षेपेण वक्तुं शक्याः किन्तु तत्र प्रयासः एषैव आसीत् तन्न धर्माणां तत्र तुलना तत्र भाषातुलनातः धर्मनिर्धारणं तस्य बै प्रोडक्ट् आसीत् किम् अनएक्सपेक्टेड बै प्रोडक्ट् एतत् एकः पक्षः अपरः पक्षः तस्य कर्मणां तत्र कर्मणां यद् ये शास्त्रीयाः ग्रन्थाः सन्ति पूर्वतनेषु अथवा पूर्वेषु राष्ट्रेषु ते मोक्षमुराचार्यैः प्राकाश्यं नीताः सेक्रेड बुक्स ऑफ द ईस्ट प्राच्य पवित्र ग्रन्थः नाम्ना प्राकाश्यम् एतत् तद् भवता कृतं तर्हि तत्पश्चात् एतेषां ग्रन्थानाम् अध्ययनात् तदुत्तरवर्तिभिः तद् एतत् धर्माणां तुलना प्रारब्धा एवं तुलनात्मकधर्मविकासः तद्विषये तत्र भवता किञ्चित् उक्तं किन्तु तद् मूलप्रयासः
प्रयत्नः आसीत् आर्यजातिधर्मविषये, पश्चात् प्रकाशनार्थम्। अन्ततो गत्वा तस्य मनपरिवर्तनम् अन्तिमकाले सञ्जातम् इत्यपि तत्र एवं अस्मिन् विषये तथा भारतविषये किञ्चित् यत् पुस्तकं विद्यते न, वाट् इण्डिया केन् टीच अस्, तादृशं किञ्चित् अस्ति, इण्डिया वाट् केन् इट् टीच अस्। तद् ये ब्रिटिश् ब्रिटानिया मध्ये, ब्रिटिश् संस्कृत नाम ब्रिटेन् ब्रिटानिया, तर्हि ब्रिटानिया मध्ये ये ICS अफसराः अधिकारिभिः ICS अधिकारिभिः तत्र गम्यते स्म एकस्मिन् स्थाने प्रशिक्षणार्थं ट्रेनिङ्ग्। तर्हि तत्र भवान् आहुतः मैक्स्मुलर् तेषां संवर्धन भाषणं कर्तुं वेलिडिक्टरी स्थाने। तर्हि तत्समये तेन यत् भाषणं दत्तं तत् प्रकाशितं गीतं अथवा गतम् अनेन नाम्ना इण्डिया वाट् केन् इट् टीच अस्। तत्र किञ्चित् परिवर्तनं दृश्यते। यतः तेन पूर्वं यः सिद्धान्तः प्रतिपादितः, कुतः आर्यजातीनां तत्र उत्पत्तिः कुतः सञ्जातः, अनन्तरं भाषायाः तत्र प्रारम्भः कुत्र सञ्जातः, यत् सर्वं तत् तेन एव निराकृतम् इत्यपि मया न निराकृतं। तेन किं कथितं, किं सञ्जातं, तत्र भवता एवं कथितं यद् आर्यशब्दः मया केवलं भाषाप्रसङ्गे प्रयुज्यते, न जातिप्रसङ्गे। एका जातिरासीत् प्रेषिता, पश्चात् सा जातिः विविधेषु भागेषु गताः, एतत् सर्वं तत्र न अहं रसं धारयामि। यत्कृते आर्यशब्दस्य प्रयोगः आर्यभाषा प्रसङ्ग एव। पश्चात् एतत् तु विदितमेव यद् अन्यजातीयाः अपि कामपि भाषां वक्तुं पारयन्ति, पश्चात् तु कालान्तरेण तामेव भाषां भाषन्ते, अपरां जात्यन्तरां भाषां स्वकीयां भाषामेव भाषन्ते। तर्हि इति धिया तत्र भवता एतत् कथितं यत् मया केवलम् एवम् अयं शब्दः प्रयुज्यते भाषा, किन्तु अन्यैः अथवा एवं एतत् स्पष्टीकरणं कृतं। पश्चात् किं सञ्जातमस्ति यत् कथं यत् भवता कथ्यते तदवलम्ब्य विकारः सञ्जायते, तस्य उदाहरणं अनेन स्पष्टीभवति। वेदेषु शब्दो विद्यते अनासः, तर्हि तस्य पारम्परिकः अर्थः अस्ति अन आस, मुखहीनः, मुख आस्यमिति मुखम्, अनास वैदिक स्वरूपः अस्ति अनास। तर्हि अनास्ति मुखहीनः इति म्लेच्छवाक् म्लेच्छवाच् यदि स्पष्टं न भाषते, तथा यथा पाश्चात्यै कथयत् इण्डियन् एक्सेण्ट् इति, तर्हि वयम् अनासाः। एवं किन्तु तत्र भवता का व्युत्पत्तिर्दत्ता कृता मोक्षमुदरेण, नासः नास्ति इति, नासिका नास्ति इति अनासः। अत एव दास्यूना तत्र नासिका पश्चात् तत्पश्चात् अन्या कल्पना यद् आर्याः भारते भारेतरात् प्रदेशात् प्रविष्टाः, पश्चात् ये जनाः अत्र आसन् तेषां नासिका नासीत्, स्नब् नोस्ड् अथवा मुख्यः नासीत्। तर्हि तादृशान् जनान् विजित्य स्वकीयं शासनम् आर्यजातिना स्थापितम्। एतत् सर्वं प्रेक्षितं
एतदपि तेनैव कथितं? एतद् अनासस्य परन्तु तस्य विप्रतिपत्तिः अनन्तरं तेन सूचितम् अथवा तत्तु अधुना आधुनिकै एवम् आधुनिकै पाश्चात्ये एतत् स्वीकृतम् अनास इति नासविहीनः अन्या जातिः नासिका विहीना अन्या जातिः या पराजिता किन्तु साम्प्रतं भारतीयै पश्चात् पाश्चात्यै विद्युत् एतत् स्थाप्यते यत् तस्मिन् मन्त्रे अन्ये शब्दाः अपि सन्ति मेघ्रवाचः एतत् सर्वं तदेव अस्ति ते सर्वे भाषाविषयिकाः सन्ति न शरीरविषयिकाः न शरीरावयवविषयिकाः साधु न भाषन्ते एते जनाः अथवा म्लेच्छ कथयन्ति म्लेच्छस्थाने तत्सर्वम् एतत् सर्वं भाषाधीनमस्ति न रूपाधीनं तर्हि अत्र अस्मिन् प्रसङ्गे अनास एव साधु व्युत्पत्तिः न नासिकाङ्गिना इति अनास तैरपि स्वीक्रियते तर्हि किन्तु तस्य दुष्प्रभावः सञ्जातः नैसमासः नास्ति न नासः अनास पश्चात् अनास अद्यत्वे पेय्ड् रिसर्च् इति जनाः वदन्ति इत्युक्ते यत् परिणामं अपेक्ष्य संशोधनं क्रियते अनेन तत् पेय्ड् रिसर्च् इति भवति इत्युक्ते वयम् एतत्तु एव परिणामं प्राप्तुम् इच्छामः तदर्थं विषयसङ्ग्रहणं शोधनं निरूपणं कर्तव्यं तर्हि इदानीं 2020 हैण्ड्सैट् उपयुज्य मैक्स् मुलर् तस्य कार्यं पेय्ड् रिसर्च् इति वक्तुं शक्यते वा? न अस्ति कस्मिन्नपि काले यत् वातावरणमस्ति तस्य प्रभावेन केनापि मुच्यते न वा इति द्रष्टव्यं तर्हि तस्मिन् काले यूरोपीयाः भारतादेशान् विजित्य तज्जातीयां स्वधर्म प्रवेशयितुं कामाः श्वेतरान् धर्मान् निन्दुः एतत् प्रभूतं धनं तेन सम्पादितं केवलं भाषान्तरेण भाषान्तरं तत्र भवता किं कृतं न भाषान्तरं कृतं तत्र भवता सायणभाष्यसहितायाः ऋग्वेदसंहितायाः प्रकाशनं कृतम् अंशतो अनुवादं च अंशतो अनुवादम् अद्यापि ऋग्वेदस्य आङ्ग्लभाषायां प्रामाणिक अनुवादः न विद्यते जर्मन भाषायां गेल्डनर महोदयस्य विद्यते सः तत् सायणाचार्यस्य भाष्येन रचितं वा अथवा स्वयं तत्र ग्रन्थः सभाष्यः प्रकाशितः किन्तु स्वानुवादे न सायणमनुसृतं तत्र विचित्रमस्ति यद् विशेषोपकारित्वेपि सायणस्य यद्यपि मोक्ष मुरळ् महोदयेन सायणीयं भाष्यं सपरिश्रमम् अधीतं प्रकाशितं च तथापि विशेषोपकारित्वेपि सायणस्य कथं वेदा न व्याख्यातव्या इत्येव सायणाद् अवगन्तव्यम् इति तत्र भवतां मतम् ओ सायण भाष्यात् अधीत्य
तर्हि वेदभाष्यं कथं न करणीयम् इति तस्मात् एतदेव अवगन्तव्यम्। पश्चात् मोक्षगुणम् उत्तरवर्तिभिः पाश्चात्यविद्वद्भिः तर्हि सारणस्य एतादृश तिरस्कारः ऊरीकृतः। मम महत् कुतूहलं वर्तते अत्र। भारतं प्रति एकं वारमपि कदापि न गतवान्। किम्? तर्हि भारतात् पण्डिताः तदा तु बहिर्न गताः, संस्कृतपण्डिताः अथवा वेदपण्डिताः तस्मिन् समये अनुभूतिं विहाय साक्षात् सम्पर्कमपि विहाय कथम् एतेन एतत् साधितम्? केवलं यतः धनं प्रभूतम् आसीत्, यथा बिलियन् जोन्स्, मोनियर् विलियम्स्, ते सर्वे कथम् एतत् साधितवन्तः? एतत् न केवलं मोक्षगुणर् विषये वक्तुं शक्यते, एवं वक्तुं शक्यते। तस्मात् यत् जेम्स् मिल् महाभागेन इतिहासरचना कृता भारतस्य, हिस्ट्री ऑफ ब्रिटिश इंडिया, हिस्ट्री ऑफ इंडिया सदृशम् अस्ति। तत्र भवान् कदापि न भारतं गतवान्। अद्यतनप्रसङ्गे जॉन स्टुअर्ट् जेम्स् मिल् पिता जॉन स्टुअर्ट् न गता। इतः बहवः सन्ति पाश्चात्याः तस्मिन् काले। तर्हि अस्मिन् विषये तेषां प्रमाणशास्त्रं किम् आसीत् तदपि केनापि स्पष्टीकृतमस्ति यत् भारते यत् किञ्चित् प्राप्तव्यमस्ति तत् ग्रन्थेषु अस्ति, तत् गत्वा किं प्राप्यते? परन्तु तत् ते ग्रन्थाः एव प्रथमे दोषभूताः। न्यूटनं मिलित्वा किं भविष्यति? प्रिन्सिपिया मध्ये यदस्ति तदेव न्यूटनीयम् अस्ति, अन्यत् किम्? साधु यदि पश्चात् तदेतद् किमिति तत् प्रसिद्धः E=mc²। ऐन्स्टैन् मिलित्वा किं भविष्यति? यस्मिन् ज्ञानपत्रे एतत् प्रतिपादितमस्ति तदेव सर्वमस्ति इति आसीत् तेषां मनसि। परन्तु अद्यत्वे तादृशविषयसङ्ग्रहणं तु न अङ्गीक्रियते। अद्यत्वे संशोधनक्षेत्रे यत् भवता आदौ कृतम् आसीत् यत् जातीनाम् इति स्पीसीस् विषये, तत् जीवविद्या क्षेत्रे जातिविषये एतत् भवेत्, एतस्तु ते मृताः, जातयः मृताः, किन्तु धर्मविषयः विषयकाः जीवन्तः जनाः। तर्हि तेषां विषये कथं तेषां मतस्य उपेक्षा शक्यते? यतः इदानीं 12 वर्षाणि यावत् अपेक्षितानि एकस्य वेदस्य अध्ययनार्थं। तत्रैव भूत्वा पाठशालायां स्थित्वा कर्तुं तदेव एकं कार्यं प्रातः आरभ्य आदिनं। तर्हि बहिः स्थित्वा एतत् सर्वं विहाय कथं तेषां तत्र तदपि अनन्तरजीवने बाल्ये किमपि न आसीत्, परन्तु अनन्तर मध्यमजीवने तेषाम् एतत् सर्वं कथं ते कृतवन्तः इति मम। किन्तु तेषां कः दृष्टिकोणः आसीत् एतत् ज्ञातव्यं। ते कथयन्ति यत् पारम्परिकमस्ति भारते तत् तुलनात्मकभाषाज्ञानरहितमस्ति। यथा विधवा इति विगता धवा यस्या सा विधवा, एतत्तु एषा व्युत्पत्ति भारते, किन्तु यूरोपीय भाषाज्ञानदृष्ट्या एतद् अशुद्धमस्ति। एवमेव असुराः न सुराः इति असुराः, एतदपि अशुद्धमस्ति। तर्हि पारम्परिकज्ञानेन किं भविष्यति? तत्तु तुलनात्मकभाषाज्ञानेनैव ऋग्वेदस्य कः वास्तविकः अर्थः अस्ति एतत् ज्ञातुं शक्यते। तस्मात् कस्मात् भारतं गन्तव्यं? परन्तु तोलनं किमर्थम् अन्य तत्र सम्बन्धः एव न वर्तते, तादृशधर्मैः सह किमर्थं तोलनम् अत्र?
यदि भाषासम्बन्धो भवेत् तर्हि विचारसम्बन्धोऽपि सञ्जायते। तर्हि तत् केवलम् ऊहा एवमस्ति, एतत् वक्तुं शक्यते, ऊहा अस्ति, किन्तु तेषां मनसि एतदस्ति। तर्हि इन्ट्यूषन् ऊहा तत्र स्थापयित्वा तस्य निरूपणार्थम् एतत् सर्वम् आगतम् इत्यपि वक्तुं शक्यते तत्र मन्ये तत्र बहूनि कारणानि सन्ति। तदपि आसीत् यत् तत्र यद् हीनभावना तेषां तत्काले तु मूर्ध्नि तिष्ठन्ति स्म। पाश्चात्याः ते हीनाः भारतीयाः। एट्ली महोदयेन तत्रापि उक्तं ब्रिटिश् लोकसभायां fallen brothers तेषाम् उद्धरणार्थं वयं तत्र कुर्मः इति सर्वं समाप्तमस्ति। एतत् प्रतिनिवर्तामहे वयं। मन्ये सर्वे शान्ताः, किञ्चित् चयनं कापेयं शक्यते। सर्वे तस्मात् सर्वान् धन्यवादे सभाजयन् सर्वं समापयित्वा स्वयं उक्तः। महान् सन्तोषः। इतोपि एकं वर्षं समयं जातं। प्रतिवर्षं कर्तव्यं। And he did. And he